सर्वं विष्णुमयं जगत्। ॐ विष्णुरविष्णुरविष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्तमानस्य अद्य श्रीब्राह्मणोणीये द्वितीयपरार्धे श्रीश्वेतवाराहकल्पे वैवस्वतामन्वन्तरे 28तमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते कलेशान्तर्गते वसन्त ऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे चैत्रमासे शुक्ले पक्षे शुक्लपक्षीया अद्य प्रतिपदायां महापर्वणपुण्यतीर्थौ अद्य सूर्यवासरान्वितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे शुग्रहेषु यथा यथा राशिस्थानयुक्तिदेषु दत्तो एवं ग्रह गुणगण विशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः स्वस्वगोत्रनामधेयः मूल्यतां मम आत्मनः श्रुति स्मृति पुराणोक्तां वेदोक्तां शास्त्रोक्तां पुण्यफलां प्राप्त्यर्थमा कायिका वाचिका मानसिका संसारिका सांसार्गिका ज्ञाता अज्ञाता सर्व दोष पाप शमनार्थमा शरीरे आरोग्यता प्राप्त्यर्थमा मनसे ईप्सिता सकलकामनयाः सर्वसिद्ध्यर्थमा श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गा।